श्रीविष्णुरष्टनामस्तोत्रम् श्रीगणेशाय नमः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गंगायां मरणं चैव दृढा भक्तिस्तु केशवे। ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतेनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति।
शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत्। त्रिसन्ध्यं यः पठेत् नित्यं दारिद्र्यं तस्य नश्यति। शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत्। गङ्गायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः। अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं
हंसं नारायणं चैव मेतनाम्राष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः अच्युतं केशवं विष्णुं हरिं सत्यं जनार्दनं हंसं नारायणं चैव मेतनाम्राष्टकं पठेत् त्रिसन्ध्यं यः पठे नित्यं दारिद्र्यं तस्य नश्यति शत्रुसैन्यं शय्याति दुःखस्वप्नो सुखदो भवेत् गंगायां मरणं चैव दृढा भक्तिस्तु केशवे ब्रह्मविद्या प्रपूतश्च तस्मात् नित्यं पठेन्नरः श्रीविष्णुरष्टनामस्तोत्रं सम्पूर्णम्।